दशरथ इव बभूयथा पुरा इति एवं भरतं प्रेक्ष्य विलपन्तं विचेतनम्। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये अयोध्याकाण्डे 81तमः सर्गः। तामार्यगणसम्पूर्णां भरतः प्रग्रहां सभां ददर्श बुद्धिसम्पन्नपूर्णचन्द्रां निशामिव। आसनानि यथा न्यायमार्याणां विशतां तदा अदृश्यत घनापाये पूर्णचन्द्रा इव शर्वरी। सा विद्वज्जनसम्पूर्णा सभा सुरुचिरा तदा अदृश्यत घनापाये पूर्णचन्द्रेव शर्वरी। राज्ञः तु प्रकृतिः सर्वा समग्रा प्रेक्ष्य धर्मवित् इदं पुरोहितः वाक्यं भरतं मृदु च अब्रवीत्। तात राजा दशरथः स्वर्गतः धर्मम् आचरन् धनधान्यवतीं स्फीतां प्रदाय पृथिवीं तव। रामः तथा सत्यधृतिः सतां धर्मम् अनुस्मरन् न अजहात् पितुरादेशं शशी ज्योत्स्नामिव उदितः। पित्रा भात्रा च ते दत्तं राज्यं निहतकण्टकम् तद्भुङ्क्ष्वमुदित अमात्यः क्षिप्रमेव अभिषेचय। उदीचाः च प्रतीचाः च दाक्षिणात्याः च केवला कोट्यापर अन्ता सामुद्रा रत्नानि अभिहरन्तु ते। तच्छ्रुत्वा भरतः वाक्यं शोकेन अभिपरिप्लुतः जगाम मनसा रामं धर्मज्ञो धर्मकाङ्क्षया। बाष्पकलया वाचा कलहंस्वरः युवा विललापसभा मध्ये जगर्हे च पुरोहितम्। चरितब्रह्मचर्यस्य विद्यास्नातस्य धीमतः धर्मे प्रयतमानस्य को राज्यं मद्विधो हरे। कथं दशरथात् जातः भवेद्राज्य अपहारकः राज्यं च अहं च रामस्य धर्मं वक्तुम् इह अर्हसि। ज्येष्ठश्रेष्ठः च धर्म आत्मा दिलीप नहुष उपमः लब्धुम् अर्हति काकुत्स्थो राज्यं दशरथो यथा। अनार्यजुष्टमस्वर्ग्यं कुर्यां पापम् अहं यदि इक्ष्वाकुरामहं लोके भवेयं कुलपांसनः। यद्धि मात्रा कृतं पापं न अहं तत् अभिरोचये। हस्थो वनदुर्गस्थं न वस्यामि कृत अंजलिः। राममेव अनुगच्छामि स राजा द्विपदांवरः। त्रयाणामपि लोकानां राघवो राज्यम् अर्हति।